दशकम् 87 कुचेलवृत्तान्तः। कुचेलनामा भवतः स तीर्थतां कथः स सान्दीपणिमन्दिरे द्विजः त्वदेकरागेण धनादिनिस्पृहो दिनानि निन्ये प्रशमी गृहाश्रमी समानशीलापि तदीयवल्लभा तथैव नोचित्थजयं समेयुषी कदाचिदूचे बतवृत्तिलब्धये रमापथिः खिन्न सखा निषेव्यते इति रीतोऽयं प्रियया क्षुधार्तया जुगुप्समानोऽपि धने मदावहे तदा त्वदालोकनकौतुकाद्ययौ वहन् पटान्ते भृतुकानुपायनम् गतोऽयमाश्चर्यमयीं भवत्पुरीं गृहेषु सेव्या भवनं समेयिवान् प्रविश्य वैकुण्ठमिवापनिवृत्तिं तवाति सम्भावनया तु किं पुनः प्रपूजितं तं प्रियया च वीजितं करे गृहीत्वा कतयः पुरा कृतं यदीन्दनार्थं गुरुदारचोदितैः अभर्तुवर्षं तदमर्षिकानने त्रपाजुषोऽस्मात् पृथुकं बलाधत प्रगृह्य मुष्टौ सकृदाशिते त्वया कृतं नन्वियतेति सम्भ्रमात् रमाखिलोपेत्यकरं रुरोधते भक्तेषु भक्तेन समानितस्त्वया पुरीं वसन्नेकनिशा महासुखं बतापरेद्युर्द्रविणं विनाययौ विचित्ररूपस्तव खल्वनुग्रहः यदि ह्ययाचिष्यमदास्य दच्युतो वदामि भार्यां किमिति व्रजन्नसौ त्वदुक्तिलीलास्मितमग्नधीः पुनः क्रमादपश्यन् मणिदीप्रमालयम् किं मार्गविभ्रंश इति भ्रमन् क्षणं गृहं प्रविष्टस्य दधर्ष वल्लभां सखीपरितां मणिहेमभूषितां बुबोध च त्वत्करुणां महाद्भुतां सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरोमृतं ययौ त्वमेव मा पूरितभक्तवाञ्छितो मरुत्पुराधीश हरस्व मे गदान्। सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द नारायण अखिल गुरो भगवन् नमस्ते। ओम श्री हरये नमः।